अद्य अहम् नॉर्थ अमेरिका मध्ये उत्तर अमेरिका मध्ये लिवर्मोर् इति स्थाने अस्मि। लिवर्मोर् इति स्थाने शिव विष्णु मन्दिरमस्ति। अत्र अहं मम ज्येष्ठ भ्रातः प्रदीप महोदयेन तस्य पत्नी श्रीलता महोदयया सह अहम् अत्र आगतवान्। अद्य 25-2020 वर्षस्य जनवरी मासस्य 17 दिनाङ्कः शनिवासरः। लिवर्मोर् इति स्थानं सन्निवेल् इति स्थानतः प्रायशः 45 मैल् दूरे अस्ति। अत्र शिवविष्णुमन्दिरमिति तेलुगुजनानां हिन्दू कल्चरल कम्युनिटी सेंटर तेषां मन्दिरमेव। अत्र अद्य आण्डाल् विवाहः इति कार्यक्रमः इदानीं भवति। मन्दिरस्य निर्माणं मन्दिरस्य तेषां सङ्घटनायाः आरम्भः 1977 वर्षे अभवत्, 1977 मध्ये। तदनन्तरं ते 80-90 वर्षे मन्दिरस्य कृते स्थाननिर्णयं स्थलक्रयणं सर्वं ते कृतवन्तः। तदनन्तरं NT रामराव इति तस्मिन् कालस्य आन्ध्रप्रदेशस्य राज्यस्य मुख्यमन्त्री अत्र आगत्य मन्दिरस्य निर्माणस्य आरम्भस्य कृते शिलाफलकं स्थापितवान्। तदनन्तरं 86-90 वर्षे मन्दिरस्य उद्घाटनम् अभवत्, निर्माणं सर्वम् अभवत्। बृहत् मन्दिरमेव लिवर्मोर् मध्ये। अत्र ये हिन्दूजनानां कृते विशेषतया आन्ध्रप्रदेश तेलङ्गानातः ये आगतवन्तः तेलुगुभक्तजनानां कृते, किन्तु अन्यजनाः अपि अत्र आगच्छन्ति एव। सर्वे हैन्दवजनाः अत्र आगच्छन्ति। इदानीम् आण्डाल् विवाहस्य कार्यक्रमः इदानीं भवति। तदनन्तरं 1986 मध्ये उक्तवान् मन्दिरस्य आरम्भः जातः। इदानीं 40 वर्षस्य ऐतिहासिक पुराणता चरित्रमस्ति मन्दिरस्य। अद्य तु विशेषदिनमेव, अतः बहवः भक्ताः अत्र आगत्य आण्डाल् विवाहस्य कार्यक्रमे भागं स्वीकुर्वन्तः सन्ति। मन्दिरस्य कृते सम्यक् व्यवस्था अस्ति। कार् पार्किङ्ग् कृते बृहत् स्थानमस्ति। मन्दिरस्य प्राङ्गणमपि पश्यतु, एतादृशी विस्तृतिः अस्ति मन्दिरस्य प्राङ्गणस्य। अत्र अहं श्रुतवान् सर्वे ईसाई जनाः एव निवसन्ति, किन्तु
तेषां मध्ये मन्दिरस्य कृते तस्मिन् काले ये स्थानक्रयणं कृत्वा मन्दिरनिर्माणं कृत्वा हैन्दवजनानां कृते अत्र मन्दिरस्य आवश्यकता अस्ति इति चिन्तयित्वा ते एतत् सर्वं तस्मिन् काले एव निर्माणं कृतवन्तः स्मः. अत्र तु श्रीलता भगिनी तु तस्याः चण्डा इति कार्यक्रमे वाद्यमेलनविषये तस्याः रुचिः अस्ति. अतः सा अत्र आगत्य तेषाम् अय्यप्पपूजासमये इत्युक्ते वृश्चिकमाससमये तेषाम् अय्यप्पपूजा भवति अत्र मन्दिरे. तस्मिन् समये आगत्य वाद्यमेलनकार्यक्रमं सा अन्य तस्याः मित्रैः सह कृतवती. अतः सा तु सम्यक् जानाति मन्दिरस्य विषयं सर्वम्. इदानीम् अहम् अत्र प्रदीप महोदयेन सह आगतवान्. पूर्वमेव उक्तवान् तेन सह अस्ति श्रीलता भगिनी अपि. सा एव अत्र मन्दिरस्य सर्वं जानाति. अतः तया सह अहम् आगतवान्. नमस्कारः महोदय. अत्र पूर्वं वाद्यमेलस्य कार्यस्य कृते आगतवती. सो यु नो अबौट् दिस् चण्डा कार्यक्रमस्य. अस्तु, बहु सम्यक् सुन्दरमन्दिरमेव. आण्डाल् विवाहस्य कार्यक्रमः इदानीं भवति. मध्ये मध्ये ते शोभायात्रायाः सर्वं स्थगनं कृत्वा तदनन्तरम् अत्र नृत्यकार्यक्रमः अपि भवति. अत्र पश्यतु, तस्यापि अहं दर्शयिष्यामि. तस्यापि आण्डाल् इति भगवतः भक्ता एव तस्याः विवाहः भगवता सह करोति इति विश्वासः, इति सङ्कल्पः. पश्यतु, विवाहसमये इदानीं तु श्रीलता भगिनी तु आण्डाल् विवाहस्य कथां जानाति. अतः सा इदानीम् एतस्य कथा विवरणं करोति. So can you explain about this Andal Vivaha and the Sankalpa behind it? Yeah, so Andal grew up as a girl who was very devoted and had pure love for Lord Vishnu. She was a baby who was found near a tulsi plant or something like that. I don't know the details of that. And then growing up, she was a divine, she was a bhakta of Lord Vishnu, and Lord Vishnu appears. So she grew up always pretending to be his wife and marrying him. And Sri Vishnu, it said that came as Ranganatha and then appeared, and they were able to marry, and she becomes one with God. And the significance is the pure love and devotion to Lord Vishnu. And it is celebrated as Andal Kalyanam during this time. Pongal Bogi in Ranganatha temple in Tamil Nadu. In Tiruchirappalli, okay. Yeah, is the one. And Andal has written Tiruppavai. There are some very sacred texts that are important for Vaishnavite Brahmins in Tamil Nadu. They are called Ayyangars. And they are usually children will learn, and they'll perform dances based on the verses from that. And it is, yeah, Tiruppavai. भवत्याः नृत्यविषये रुचिः अस्ति, अतः भवती जानाति. अस्तु अस्तु, धन्यवादः. धन्यवादः.